अध्याय 12 में ओ विद्युद्दाम समप्रभा मृगपतिस्कंधस्थिता भीषण कन्या भी करवाल खेट विलसद्धस्ता भीरा सेविता हस्तैश्चक्र गदा सिखेट विशिखा चापं गुणं तर्जनी बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे ॐ देव्युवाच एभिस्तवश्च मां नित्यम् तुष्यति यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयं मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वत् वधं शुंभानि शुंभयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दस्युतो वानराजतः न शस्त्रानलतो योधा कदाचित् संभविष्यति तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वत्सयनं हितत् उपसर्गान् शेषांस्तु महामारी समुद्भवा तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रैतत्पठ्यते सम्यं नित्यमायतने मम सदा नत्तद्विमोक्षामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजाया अग्निकारे महोत्सवे सर्वं ममैतन्माहात्म्यम् उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृता प्रतिक्षिप्याम्यहं प्रीत्या वह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं
श्रुत्वा भक्ति समन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम। उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नृभिर्द्रष्टं सुस्वप्नम् उपजायते। बालग्रहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। दुर्वृत्तानामशेषाणां बलहानिकरं परम् रक्षो भूतपिशाचानां पठनादेवनाशनम्। सर्वममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्ध्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम्। अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सत्कृत्सुचरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति। रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणम्। तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते। युष्माभिः स्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तीं शुभं मतिम्। अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः। राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आधूर्णितो वा तेन स्थितः
ओते महानवे। पपत्सु चापि शस्त्रेषु संग्रामे भृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत संकटात् मम प्रभावात् सिंहाद्या दस्यवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिर्वाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत। तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः। दैत्याश्च देव्या निहते शुम्भे देवरिपौयुधि जगद्विध्वंसिनी तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषः पातालमाययुः। एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम्। सैव विश्वं प्रसूयते सायाचिता च विज्ञानं तुष्टा रुद्धिं प्रयच्छति। व्याप्तं तैतत् सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महामारी स्वरूपया। सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी। भवकाले नृणां सैव लक्ष्मीर्वृद्धि प्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते। स्तुता सम्पूजिता पुष्पैर् धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभां।